मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। पूर्वतनपाठे वयं भूतकृदन्तरूपेषु पुल्लिङ्गरूपाणि कथं भवन्ति इति सम्यक् ज्ञातवन्तः। इतः परम् अस्मिन् पाठे स्त्रीलिङ्गरूपाणि कथं भवन्ति इति जानीमः। आदौ एकं सम्भाषणमस्ति। मातुः पुत्र्याश्च इदं सम्भाषणमस्ति। भवन्तः एतत् सम्भाषणं पठन्तु शृण्वन्तु च। अम्ब, अहम् आगतवती। विजये, किमर्थं विलम्बः? अद्य विद्यालये कोऽपि कार्यक्रमः आसीत्। अहं तत्र भागं गृहीतवती। भवती किं कृतवती? अहं गीतं गीतवती। एवं वा? अध्यापिका किम् उक्तवती? सा सर्वान् बालकान् श्लाघितवती, किन्तु रमा कोलाहलं कृतवती। अतः अध्यापिका तां तर्जितवती। तदा रमा रुदितवती। अनन्तरं? परह्यः विद्यालये स्पर्धा आसीत् किल? नलिनी तत्र जयं प्राप्तवती। मुख्याध्यापिका तस्यै पारितोषिकं दत्तवती। नलिनी सर्वेभ्यः पारितोषिकं दर्शितवती। अनन्तरं गृहं नीतवती। भवतु, विलम्बः किमर्थम्? तावत्पर्यन्तम् अहं घटीम् एव न दृष्टवती, समयमेव न ज्ञातवती, अतः विलम्बः जातः। एवं वा? अहं मधुरं कृतवती, ददामि, भवती खादतु। भूतकृदन्तस्य एकवचनरूपाणि स्त्रीलिङ्गे अत्र प्रयुक्तानि सन्ति। एकवचनरूपस्य अन्ते वती इति भवति। एतेषां रूपाणां ज्ञानार्थं वयम् इदानीम् एकम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा एतेषां लट् लकाररूपाणां क्तवतु प्रत्ययान्तरूपाणि लिखन्तु। यथा गच्छति गतवती, पठति पठितवती, लिखति लिखितवती, जानाति ज्ञातवती, हसति हसितवती, पिबति पीतवती, नयति नीतवती, करोति कृतवती, शृणोति श्रुतवती, प्रक्षालयति प्रक्षालितवती, उत्तिष्ठति उत्थितवती, उपविशति उपविष्टवती, स्थापयति स्थापितवती, स्मरति स्मृतवती, क्रीणाति क्रीतवती, निन्दति निन्दितवती, इच्छति इष्टवती, आनयति आनीतवती, ददाति दत्तवती, प्रेषयति प्रेषितवती, रोदिति रुदितवती, चिन्तयति। चिन्तितवती। भवन्तः इदानीं स्त्रीलिङ्गे एकवचनरूपं कथं भवति इति सम्यक् ज्ञातवन्तः। इदानीं बहुवचनरूपं कीदृशं भवति इति जानीमः। तदर्थम् आरम्भे एतम् अनुच्छेदं पठन्तु। दशरथमहाराजस्य कौसल्या, सुमित्रा, कैकेयी चेति तिस्रः भार्याः आसन्। ताः जीवने आरम्भे अत्यन्तं सुखम् अनुभूतवत्यः, किन्तु अपत्यानि न सन्ति इति प्रतिदिनं रुदितवत्यः। ततः कुलगुरोः वसिष्ठस्य मार्गदर्शनं प्राप्तवत्यः।
सर्वान् देवान् पूजितवत्यः निर्धनेभ्यः दानं दत्तवत्यः दशरथेन यदा पुत्रकामेष्टिः आचरिता तदा तत्र भागं गृहीतवत्यः यज्ञपुरुषात् प्राप्तं पायसं सेवितवत्यः अनन्तरं गर्भं धृतवत्यः कालेन पुत्रान् प्रसूतवत्यः नितरां हृष्टवत्यः च भूतकृदन्तस्य बहुवचनरूपाणि स्त्रीलिङ्गे अत्र प्रयुक्तानि सन्ति। बहुवचनरूपस्य अन्ते वत्यः इति भवति। इदानीम् एतद्विषये वयम् एकम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा एतेषां बहुवचनरूपाणि लिखन्तु। उदाहरणं गतवती, गतवत्यः, पठितवती, पठितवत्यः स्थितवती, स्थितवत्यः इष्टवती, इष्टवत्यः लिखितवती, लिखितवत्यः उक्तवती, उक्तवत्यः कृतवती, कृतवत्यः श्रुतवती, श्रुतवत्यः पृष्टवती, पृष्टवत्यः क्षालितवती, क्षालितवत्यः पीतवती, पीतवत्यः दत्तवती, दत्तवत्यः खादितवती, खादितवत्यः गणितवती, गणितवत्यः दृष्टवती, दृष्टवत्यः चिन्तितवती, चिन्तितवत्यः हसितवती, हसितवत्यः रुदितवती, रुदितवत्यः हृष्टवती, हृष्टवत्यः प्रसूतवती, प्रसूतवत्यः नीतवती, नीतवत्यः मिलितवती। मिलितवत्यः एवं स्त्रीलिङ्गे बहुवचनरूपाणि कथं भवन्ति इति वयं ज्ञातवन्तः। मित्राणि, एतद्विषये अग्रिमम् अभ्यासं वयम् इदानीं कुर्मः। एतेषां वाक्यानां वचनपरिवर्तनं कुर्वन्तु। एकवचनतः बहुवचनं प्रति परिवर्तनं करणीयम्। यथा बालिका विद्यालयं गतवती, बालिकाः विद्यालयं गतवत्यः। महिला श्लोकं रचितवती, महिलाः श्लोकं रचितवत्यः। एषा गीतं गीतवती, एताः गीतं गीतवत्यः। भगिनी पत्रं प्रेषितवती, भगिन्यः पत्रं प्रेषितवत्यः। न्यायवादिनी वादं कृतवती, न्यायवादिन्यः वादं कृतवत्यः। अधिकारिणी सूचनाः दत्तवती, अधिकारिण्यः सूचनाः दत्तवत्यः। एषा चोरं निन्दितवती, एताः चोरं निन्दितवत्यः। भवती चायं पीतवती, भवत्यः चायं पीतवत्यः। अहं तस्य विचारं न इष्टवती, वयं तस्य विचारं न इष्टवत्यः। सा वार्तापत्रिकां पठितवती, ताः वार्तापत्रिकां पठितवत्यः। अम्बा शिशुम् उन्नीतवती, अम्बाः शिशुम् उन्नीतवत्यः। इदानीम् अन्यम् अभ्यासं कुर्मः। आवरणे दत्तस्य क्रियापदस्य उचितं भूतकृदन्तरूपं वदन्तु। आरम्भे पुल्लिङ्गे। यथा रामः
सङ्गीतं शृणोति रामः सङ्गीतं श्रुतवान् विज्ञानी नूतनं संशोधनं करोति विज्ञानी नूतनं संशोधनं कृतवान् जनाः उत्सवम् आचरन्ति जनाः उत्सवम् आचरितवन्तः कलाकारः पारितोषिकं प्राप्नोति कलाकारः पारितोषिकं प्राप्तवान् दुष्टाः सर्वान् निन्दन्ति दुष्टाः सर्वान् निन्दितवन्तः प्रधानमन्त्री सचिवैः मिलति प्रधानमन्त्री सचिवैः मिलितवान् ते देवं पूजयन्ति ते देवं पूजितवन्तः सः नूतनां घटीं धरति सः नूतनां घटीं धृतवान् ग्राहकाः वस्तूनि क्रीणन्ति ग्राहकाः वस्तूनि क्रीतवन्तः सेवकः भूमिं मार्जयति सेवकः भूमिं मार्जितवान् कविः स्वरचितं ग्रन्थं प्रकाशयति कविः स्वरचितं ग्रन्थं प्रकाशितवान् इदानीं स्त्रीलिङ्गरूपाणाम् अभ्यासं कुर्मः स्त्रीलिङ्गे यथा पङ्कजा दुर्गां पूजयति पङ्कजा दुर्गां पूजितवती विमला विषयं जानाति विमला विषयं ज्ञातवती महिलाः विहारार्थं गच्छन्ति महिलाः विहारार्थं गतवत्यः भगिन्यः तस्य विचारम् अङ्गीकुर्वन्ति भगिन्यः तस्य विचारम् अङ्गीकृतवत्यः वत्सला गुरुं प्रश्नं पृच्छति वत्सला गुरुं प्रश्नं पृष्टवती बालिकाः विद्यालयतः प्रत्यागच्छन्ति बालिकाः विद्यालयतः प्रत्यागतवत्यः राधिका संस्कृतपत्रिकां पठति राधिका संस्कृतपत्रिकां पठितवती महिलाः धनं सङ्गृह्णन्ति महिलाः धनं सङ्गृहीतवत्यः लीलावती शास्त्रस्य अध्ययनं करोति लीलावती शास्त्रस्य अध्ययनं कृतवती मातरः शिशून् लालयन्ति मातरः शिशून् लालितवत्यः अम्बा दीपं ज्वालयति अम्बा दीपं ज्वालितवती वयम् अग्रिमे पाठे मेलिष्यामः नमो नमः